श्रीशुक्रस्तोत्रम् नमस्ते भार्गवश्रेष्ठ देवदानवपूजित वृष्टिरोधप्रकर्त्रे च वृष्टिकर्त्रे नमो नमः। देवयानी पीतस्तुभ्यं वेदांगपारगः परेण तपसा शुद्ध शंकरो लोकशंकरः। प्राप्तो विद्यां जीवनाख्यां तस्मै शुक्रात्मने नमः। नमस्तस्मै भगवते भृगुपुत्राय वेधसे तारामण्डलमध्यस्थ स्वभासा भसिताम्बरः। यस्य द्वयोर्जगत्सर्वं मङ्गलाहं भवेद्दिह। अस्तं याते ह्रियरिष्टं स्यात् तस्मै मङ्गलरूपिणे। त्रिपुरावासिनो दैत्यान् शिवबाणप्रपीडितान् विद्याजीवयच्छुक्रो वा नमस्ते भृगुनन्दन। ययाति गुरुवे तुभ्यं नमस्ते कविनन्दन। बलिराज्यप्रदो जीवस् तस्मै जीवात्मने नमः। भार्गवाय नमस्तुभ्यं पूर्वं गिरिवाणवन्दितं जीवपुत्राय यो विद्यां प्रादात् तस्मै नमो नमः। नमः शुक्राय काव्याय भृगुपुत्राय धीमहि। नमः कारणरूपाय नमस्ते कारणात्मने। स्तौराजमिदं पुण्यं भार्गवस्य महात्मनः। यः पठे शृणुयाद् वापि लभते वाञ्छितफलं। पुत्रकामो लभेत् पुत्रान् श्रीकामो लभते श्रियम्। राज्यकामो लभेद् राज्यं स्त्रीकामः स्त्रियमुत्तमाम्। भृगुवारे प्रयत्नेन पठितव्यं सामहितैः। अन्यवारे तु होरायां पूजयेद् भृगुनन्दनं। रोगार्तो मुच्यते रोगात् भयार्तो मुच्यते भयात्। यद्यत् प्रार्थयते वस्तु तत्तत् प्राप्नोति सर्वदा। प्रातः काले प्रकृतव्या भृगुपूजा प्रयत्नतः। सर्वपापविनिर्मुक्तः प्राप्नुयात् शिवसन्निधिः।